शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये कूजन्तम् राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविताशाखाम् वन्दे वाल्मीकिकोकिलम् वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादम् को न याति पराम् गतिम् यः पिबन् सततम् रामचरितामृतसागरम् अतृप्तस्तम् मुनिम् वन्दे प्राचेतसमकल्मषम् गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् रामायणमहामाला रत्नम् वन्दे नीलात्मजम् अञ्जनानन्दनम् वीरम् जानकीशोकनाशनम् कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धोः सलिलम् सलीलम् यः शोकवह्निम् जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तम् प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीय विग्रहम् पारिजाततरुमूलवासिनम् भावयामि पवमाननन्दनम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिम् नमत राक्षसान्तकम् मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि यः कर्णाञ्जलिसम्पुटैरहरहः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितम् रामायणाख्यम् मधु जन्मव्याधिजरा विपत्तिमरणैरत्यन्तसोपद्रवम् संसारम् स विहाय गच्छति पुमान् विष्णोः पदम् शाश्वतम् तदुपगतसमाससन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितम् मुनिप्रणीतम् दशशिरसश्च वधम् निशामयध्वम् वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातु भुवनम् पुण्या रामायणमहानदी श्लोकसारसमाकीर्णम् सर्गकल्लोलसङ्कुलम् काण्डग्राहमहामीनम् वन्दे रामायणार्णवम् वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेदसादासीत् साक्षाद् रामायणात्मना वैदेही सहितम् सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वम् मुनिभ्यः परम् व्याख्यान्तम् भरतादिभिः परिवृतम् रामम् भजे श्यामलम् वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोर्वायुवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिम् रामम् भजे श्यामलम् नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः अथ 46 सर्गः हतेषु तेषु पुत्रेषु दितिः परमदुःखिता मारीचम् कश्यपम् नाम भर्तारमिदमब्रवीत् हतपुत्रास्मि भगवंस्तव पुत्रैर्महाबलैः शक्रहन्तारमिच्छामि पुत्रम् दीर्घतपोर्जितम् साहम् तपश्चरिष्यामि गर्भम् मे दातुमर्हसि ईश्वरम् शक्रहन्तारम् त्वमनुज्ञातुमर्हसि तस्यास्तद्वचनम् श्रुत्वा मारीचः कश्यपस्तदा प्रत्युवाच महातेजादितिम् परमदुःखिता एवम् भवतु भद्रम् ते शुचिर्भवतपोधने जनयिष्यसि पुत्रम् त्वम् शक्रहन्तारमाहवे पूर्णे वर्षसहस्रे तु शुचिर्यदि भविष्यसि पुत्रम् त्रैलोक्यहन्तारम् मत्तस्त्वम् जनयिष्यसि एवमुक्त्वा महातेजाः पाणिना सम्ममार्जता तामालभ्यत तस्वस्ति इत्युक्त्वा तपसे ययौ गते तस्मिन्नरश्रेष्ठदितिः परमहर्षिता कुशप्लवम् समासाद्य तपस्तेपे सुदारुणम् तपस्तस्याम् हि कुर्वत्याम् परिचर्याम् चकारः सहस्राक्षो नरश्रेष्ठ परया गुणसम्पदा अग्निम् कुशान् काष्ठमपः फलम् मूलम् तथैव च न्यवेदयत्सहस्राक्षो यच्चान्यदपि काङ्क्षितम् गात्रसंवाहनैश्चैव श्रमापनयनैस्तथा
शक्रः सर्वेषु कालेषु दितिम् परिचचारः पूर्णे वर्षसहस्रे सा दशोने रघुनन्दना दितिः परमसंहृष्टा सहस्राक्षमथा ब्रवीत् तपश्चरन्त्या वर्षाणि 10 वीर्यवताम् वरा अवशिष्टानि भद्रन्ते भ्रातरम् द्रक्ष्यसे ततः यमहम् त्वत्कृते पुत्रतमाधास्ये जयोत्सुकम् त्रैलोक्यविजयम् पुत्र सह भोक्ष्यसि विज्वरा याचितेन सुरश्रेष्ठ पित्रा तव महात्मना वरो वर्षसहस्रान्ते मम दत्तः सुतम् प्रति इत्युक्त्वा च दितिस्तत्र प्राप्ते मध्यम् दिनेश्वरे निद्रयापहृता देवी पादौ कृत्वाथ शीर्षतः दृष्ट्वा तामशुचिम् शक्रः पादयोः कृतमूर्धजा शिरस्थाने कृतौ पादौ जहास च मुमोद च तस्याः शरीरविवरम् प्रविवेश पुरन्दरः गर्भम् च सप्तधारामचिच्छेद परमात्मवान् भिद्यमानस्ततो गर्भो वज्रेण शतपर्वणा रुरोद सुस्वरम् राम ततो दितिरबुध्यत मारुदो मारुदश्चेति गर्भम् शक्रोऽभ्यभाषत बिभेद च महातेजा रुदन्तमपि वासवः न हन्तव्यमित्येवम् दितिरब्रवीत् निष्पपात ततः शक्रो मातुर्वचनगौरवात् प्राञ्जलिर्वज्रसहितो दितिम् शक्रोऽभ्यभाषत अशुचिर्देवि 7 पादयोः कृतमूर्धजा तदन्तरमहम् लब्ध्वा शक्रहन्तारमाहवे अभिन्दम् 7 देवि तन्मे त्वम् क्षन्तुमर्हसि इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 46 सर्गः। अथ 47 सर्गः। सप्तधातुकृते गर्भे दितिः परमदुःखिता सहस्राक्षम् दुराधर्षम् वाक्यम् सानुनया ब्रवीत् ममापराधात् गर्भोऽयम् 7 शकलीकृतः नापराधो हि देवेश तवात् प्रबलसूदना प्रियम् त्वत्कृतमिच्छामि मम गर्भविपर्यये मरुताम् 7 सप्तानाम् स्थानपाला भवन्तु ते वातस्कन्धा इमे 7 चरन्तु दिवि पुत्रका मारुता इति विख्याता दिव्यरूपा ममात्मजाः ब्रह्मलोकम् चरत्वेक इन्द्रलोकम् तथा परः दिव्यवायुरिति ख्यातस्तृतीयोऽपि महायशाः 4 सुरश्रेष्ठ दिशो वै तव शासनात् सञ्चरिष्यन्ति भद्रन्ते कालेन हि ममात्मजाः त्वत्कृतेनैव नाम्ना वै मारुता इति विश्रुताः तस्यास्तद्वचनम् श्रुत्वा सहस्राक्षः पुरन्दरः उवाच प्राञ्जलिर्वाक्यमितीदम् बलसूदनः सर्वमेतद्यथोक्तम् ते भविष्यति न संशयः विचरिष्यन्ति भद्रन्ते देवरूपास्तवात्मजाः एवम् तौ निश्चयम् कृत्वा माता पुत्रौ तपोवने जग्मतुस्त्रिदिवम् रामकृतार्थाविति न श्रुतम् एष देशः स काकुत्स्थ महेन्द्राध्युषितः पुरा दितिम् यत्र तपःसिद्धामेवम् परिचचारसः इक्ष्वाकोऽस्तु नरव्याघ्रपुत्रः परमधार्मिकः अलम्बुषायामुत्पन्नो विशाल इति विश्रुतः तेन चासीदि हस्थाने विशालेति पुरीकृता विशालस्य सुतो राम हेमचन्द्रो महाबलः सुचन्द्र इति विख्यातो हेमचन्द्रादनन्तरः सुचन्द्रतनयो नाम धूम्राश्व इति विश्रुतः धूम्राश्वतनयश्चापि सृञ्जयः समपद्यत सृञ्जयस्य सुतः श्रीमान् सह देवः प्रतापवान् कुशाश्वः सह देवस्य पुत्रः परमधार्मिकः कुशाश्वस्य महातेजाः सोमदत्तः प्रतापवान् सोमदत्तस्य पुत्रस्तु काकुत्स्थ इति विश्रुतः तस्य पुत्रो महातेजाः सम्प्रत्येष पुरीमिमाम् आवसत्परमप्रख्यः सुमतिर्नाम दुर्जयः इक्ष्वाकोऽस्तु प्रसादेन सर्वे वैशालिका नृपाः दीर्घायुषो महात्मानो वीर्यवन्तः सुधार्मिकाः इहाद्य रजनीमेकाम् सुखम् स्वप्स्यामहे वयम् श्वः प्रभाते नरश्रेष्ठ जनकम् द्रष्टुमर्हसि सुमतिस्तु महातेजा विश्वामित्रमुपागतम् श्रुत्वा नरवरश्रेष्ठः प्रत्यागच्छन् महायशाः पूजाम् च परमाम् कृत्वा सोपाध्यायः स बान्धवः प्राञ्जलिः कुशलम् पृष्ट्वा विश्वामित्रमथाब्रवीत् धन्योऽस्म्यनुगृहीतोऽस्मि यस्य मे विषयम् मुने सम्प्राप्तो दर्शनम् चैव नास्ति धन्यतरो मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 47 सर्गः।
अथाष्टाचत्वारिंशः सर्गः। पृष्ट्वा तु कुशलम् तत्र परस्परसमागमे कथान्ते सुमतिर्वाक्यम् व्याजहार महामुनिम्। इमौ कुमारौ भद्रम् ते देवतुल्यपराक्रमौ गजसिंहगती वीरौ शार्दूलवृषभोपमौ पद्मपत्रविशालाक्षौ खड्गतूणीधनुर्धरौ अश्विनाविव रूपेण समुपस्थितयौवनौ यदृच्छयैव गाम् प्राप्तौ देवलोकादिवामरौ कथम् बध्यामिह प्राप्तौ किमर्थम् कस्य वा मुने भूषयन्ताविमम् देशम् चन्द्रसूर्याविवाम्बरम् परस्परेण सदृशौ प्रमाणेऽङ्गितचेष्टितैः किमर्थम् च नरश्रेष्ठौ सम्प्राप्तौ दुर्गमे पथि परायुधधरौ वीरौ श्रोतुमिच्छामि तत्त्वतः तस्य तद्वचनम् श्रुत्वा यथा वृत्तम् न्यवेदयत् सिद्धाश्रमनिवासम् च राक्षसानाम् वधम् यथा विश्वामित्रवचः श्रुत्वा राजा परमविस्मितः अतिथि परमम् प्राप्तौ पुत्रौ दशरथस्य तौ पूजयामास विधिवत् सत्कारार्हौ महाबलौ ततः परमसत्कारम् सुमतेः प्राप्य राघवौ उष्य तत्र निशामेकाम् जग्मतुर्मिथिलाम् ततः ताम् दृष्ट्वा मुनयः सर्वे जनकस्य पुरीम् शुभाम् साधु साध्विदिशम् सन्तो मिथिलाम् समपूजयन् मिथिलोपवने तत्र आश्रमम् दृश्य राघवः पुराणम् निर्जनम् रम्यम् पप्रच्छ मुनिपुङ्गवम् इदमाश्रमसङ्काशम् किन्विदम् मुनिवर्जितम् श्रोतुमिच्छामि भगवन् कस्यायम् पूर्व आश्रमः तच्छ्रुत्वा राघवेणोक्तम् वाक्यम् वाक्यविशारदः प्रत्युवाच महातेजा विश्वामित्रो महामुनिः हन्त ते कथयिष्यामि शृणु तत्त्वेन राघव यस्यैतदाश्रमपदम् शब्दम् कोपान् महात्मनः गौतमस्य नरश्रेष्ठ पूर्वमासीन्महात्मनः आश्रमो दिव्यसङ्काशः सुरैरपि सुपूजितः स चात्र तप आतिष्ठदहल्या सहितः पुरा वर्षपूगान्यनेकानि राजपुत्रमहायशः तस्यान्तरम् विदित्वा च सहस्राक्षः शचीपतिः मुनिवेशधरो भूत्वा अहल्यामिदमब्रवीत् ऋतुकालम् प्रतीक्षन्ते नार्थिनः सुसमाहिते सङ्गमम् त्वहमिच्छामि त्वया सह सुमध्यमे मुनिवेशम् सहस्राक्षम् विज्ञाय रघुनन्दन मतिम् चकार दुर्मेधा देवराजकुतूहलात् अथाब्रवीत् सुरश्रेष्ठम् कृतार्थेनान्तरात्मना कृतार्थास्मि सुरश्रेष्ठ गच्छ शीघ्रमितः प्रभो आत्मानम् माम् च देवेश सर्वथा रक्ष गौतमात् इन्द्रस्तु प्रहसन् वाक्यमहल्यामिदमब्रवीत् शुश्रोणि परितुष्टोऽस्मि गमिष्यामि यथा गतम् एवम् सङ्गम्य तु तदा निश्चक्रामोटजात्ततः ससम्भ्रमात्वरन् राम शङ्कितो गौतमम् प्रति गौतमम् सददर्शाथ प्रविशन्तम् महामुनिम् देवदानवदुर्धर्षम् तपोबलसमन्वितम् तीर्थोदकपरिक्लिन्नम् दीप्यमानमिवानलम् गृहीतसमिधम् तत्र सकुशम् मुनिपुङ्गवम् दृष्ट्वा सुरपतिस्तस्थो विषण्णवदनोऽभवत् अथ दृष्ट्वा सहस्राक्षम् मुनिवेशधरम् मुनिः दुर्वृत्तम् वृत्तसम्पन्नो रोषाद्वचनमब्रवीत् मम रूपम् समास्थाय कृतवानसि दुर्मते अकर्तव्यमिदम् यस्माद्विफलस्त्वम् भविष्यसि गौतमेनैव मुक्तस्य सुरोषेण महात्मना पेततुर्वृषणौ भूमौ सहस्राक्षस्य तत्क्षणात् तथा शप्त्वा च वैशक्रम् भार्यामपि च शप्तवान् इह वर्षसहस्राणि बहूनि निवसिष्यसि वातभक्षानि राहारा तप्यन्ती भस्मशायिनी अदृश्या सर्वभूतानामाश्रमेऽस्मिन् वसिष्यसि यदा त्वेतद्वनम् घोरम् रामो दशरथात्मजः आगमिष्यति दुर्धर्षस्तदा पूता भविष्यसि तस्यातिथ्येन दुर्वृत्ते लोभमोहविवर्जिता मत्सकाशम् मुदा युक्ता स्वम् वपुर्धारयिष्यसि एवमुक्त्वा महातेजा गौतमो दुष्टचारिणी इममाश्रममुत्सृज्य सिद्धचारणसेविते हिमवच्छिखरे रम्ये तपस्तेपे महातपाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 48 सर्गः। अथैकोनपञ्चाशः सर्गः। अफलस्तु ततः शक्रो देवानग्निपुरोगमान् अब्रवीत्रस्तनयनः सिद्धगन्धर्वचारणान् कुर्वता तपसो विघ्नम् गौतमस्य महात्मनः क्रोधमुत्पाद्य हि मया सुरकार्यमिदम् कृतम् अफलोऽस्मि कृतस्तेन क्रोधात् सा च निराकृता
शापमोक्षेण महता तपोस्यापहृतम् मया तन्माम् सुरवराः सर्वे सर्षिसङ्घाः सचारणाः सुरकार्यकरम् यूयम् सफलम् कर्तुमर्हथ शतक्रतोर्वचः श्रुत्वा देवाः साग्निपुरोगमाः पितृदेवानुपेत्याहुः सर्वे सह मरुद्गणैः अयम् मेषः स वृषणः शक्रो ह्यवृषणः कृतः मेषस्य वृषणौ गृह्य शक्रायाशु प्रयच्छत अफलस्तु कृतो मेषः पराम् तुष्टिम् प्रदास्यति भवताम् हर्षणार्थम् च ये च दास्यन्ति मानवाः अक्षयम् हि फलम् तेषाम् यूयम् दास्यथ पुष्कलम् अग्नेस्तु वचनम् श्रुत्वा पितृदेवाः समागताः उत्पाट्यमेष वृषणौ सहस्राक्षेऽन्यवेशयन् तदा प्रभृति काकुत्स्थ पितृदेवाः समागताः अफलान् भुञ्जते मेषान् फलैस्तेषामयोजयन् इन्द्रस्तु मेषवृषणस्तदा प्रभृतिराघव गौतमस्य प्रभावेण तपसा च महात्मनः तदा गच्छ महातेज आश्रमम् पुण्यकर्मणः तारयैनाम् महाभागामहल्याम् देवरूपिणीम् विश्वामित्रवचः श्रुत्वा राघवः सह लक्ष्मणः विश्वामित्रम् पुरस्कृत्य आश्रमम् प्रविवेशः ददर्श च महाभागाम् तपसा द्योतितप्रभाम् लोकैरपि समागम्य दुर्निरीक्ष्याम् सुरासुरैः प्रयत्नान् निर्मिताम् धात्रा दिव्याम् मायामयीमिव धूमेनाभिपरीताङ्गीम् दीप्तामग्निशिखामिव सतुषारावृताम् साभ्राम् पूर्णचन्द्रप्रभामिव मध्येऽम्भसो दुराधर्षाम् दीप्ताम् सूर्यप्रभामिव सा हि गौतमवाक्येन दुर्निरीक्ष्या बभूवः त्रयाणामपि लोकानाम् यावद्रामस्य दर्शनम् शापस्यान्तमुपागम्य तेषाम् दर्शनमागता राघवौ तु तदा तस्याः पादौ जगृहतुर्मुदा स्मरन्ती गौतमवचः प्रतिजग्राहसाहितौ पाद्यमर्घ्यम् तथा तिथ्यम् चकार सुसमाहिता प्रतिजग्राह काकुत्स्थो विधिदृष्टेन कर्मणा पुष्पवृष्टिर्महत्यासीद्देवदुन्दुभिनिस्वनैः गन्धर्वाप्सरसाम् चैव महानासीत् समुत्सवः साधु साध्विति देवास्तामहल्याम् समपूजयन् तपोबलविशुद्धाङ्गीम् गौतमस्य वशानुगाम् गौतमोऽपि महातेजा अहल्या सहितः सुखी रामम् सम्पूज्य विधिवत्तपस्तेपे महातपाः रामोऽपि परमाम् पूजाम् गौतमस्य महामुनेः सकाशाद्विधिवत्प्राप्य जगाम मिथिलान्ततः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 49 सर्गः। अथ 50 सर्गः। ततः प्रागुत्तराम् गत्वा रामः सौमित्रिणा सह विश्वामित्रम् पुरस्कृत्य यज्ञवाटमुपागमत् रामस्तु मुनिशार्दूलमुवाच सह लक्ष्मणः साध्वी यज्ञसमृद्धिर्हि जनकस्य महात्मनः बहूनीह सहस्राणि नानादेशनिवासिनाम् ब्राह्मणानाम् महाभागवेदाध्ययनशालिनाम् ऋषिवाटाश्च दृश्यन्ते शकटीशतसङ्कुलाः देशो विधीयताम् ब्रह्मन् यत्र वत्स्यामहे वयम् रामस्य वचनम् श्रुत्वा विश्वामित्रो महामुनिः निवासमकरोद्देशे विविक्ते सलिलान्विते विश्वामित्रमनुप्राप्तम् श्रुत्वा नृपवरस्तदा शतानन्दम् पुरस्कृत्य पुरोहितमनिन्दितः ऋत्विजोऽपि महात्मानस्त्वर्घ्यमादाय सत्वरम् प्रत्युज्जगाम सहसा विनयेन समन्वितः विश्वामित्राय धर्मेण ददौ धर्मपुरस्कृतम् प्रतिगृह्यतु ताम् पूजाम् जनकस्य महात्मनः पप्रच्छ कुशलम् राज्ञो यज्ञस्य च निरामयम् सतांश्चाथ मुनीन् पृष्ट्वा सोपाध्याय पुरोधसः यथार्हमृषिभिः सर्वैः समागच्छत् प्रहृष्टवत् अथ राजा मुनिश्रेष्ठम् कृताञ्जलिरभाषत आसने भगवानास्ताम् सहैभिर्मुनिपुङ्गवैः जनकस्य वचः श्रुत्वा निशसाद महामुनिः पुरोधारित्विजश्चैव राजा च सह मन्त्रिभिः आसनेषु यथा न्यायमुपविष्टाः समन्ततः दृष्ट्वा स नृपतिस्तत्र विश्वामित्रमथाब्रवीत् अद्य यज्ञसमृद्धिर्मे सफला दैवतैः कृता अद्य यज्ञफलम् प्राप्तम् भगवद्दर्शनान्मया धन्योऽस्म्यनुगृहीतोऽस्मि यस्य मे मुनिपुङ्गव यज्ञोपसदनम् ब्रह्मन् प्राप्तोऽसि मुनिभिः सह 12 तु ब्रह्मर्षे दीक्षामाहुर्मनीषिणः ततो भागार्थिनो देवान् द्रष्टुमर्हसि कौशिका
इत्युक्त्वा मुनिशार्दूलम् प्रहृष्टवदनस्तदा पुनस्तम् परिपप्रच्छ प्राञ्जलिः प्रयतो नृपः इमौ कुमारो भद्रम् ते देवतुल्यपराक्रमौ गजतुल्यगती वीरौ शार्दूलवृषभोपमौ पद्मपत्रविशालाक्षौ खड्गतूणीधनुर्धरौ अश्विनाविव रूपेण समुपस्थितयौवनौ यदृच्छयेव गाम् प्राप्तौ देवलोकादिवामरौ कथम् बध्यामिह प्राप्तौ किमर्थम् कस्य वा मुने परायुधधरौ वीरौ कस्य पुत्रौ महामुने भूषयन्ताविमम् देशम् चन्द्रसूर्याविवाम्बरम् परस्परस्य सदृशौ प्रमाणेऽङ्गितचेष्टितैः काकपक्षधरौ वीरौ श्रोतुमिच्छामि तत्त्वतः तस्य तद्वचनम् श्रुत्वा जनकस्य महात्मनः न्यवेदयदमेयात्मा पुत्रौ दशरथस्य तौ सिद्धाश्रमनिवासम् च राक्षसानाम् वधम् तथा तत्रागमनमव्यग्रम् विशालायाश्च दर्शनम् अहल्यादर्शनम् चैव गौतमेन समागमम् महाधनुषि जिज्ञासाम् कर्तुमागमनम् तथा एतत्सर्वम् महातेजा जनकाय महात्मने निवेद्य विररामाथ विश्वामित्रो महामुनिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 50 सर्गः। अथैक50 सर्गः। तस्य तद्वचनम् श्रुत्वा विश्वामित्रस्य धीमतः हृष्टरोमा महातेजाः शतानन्दो महातपाः गौतमस्य सुतो ज्येष्ठस्तपसा द्योतितप्रभः रामसन्दर्शनादेव परम् विस्मयमागतः एतौ निषण्णौ सम्प्रेक्ष्य शतानन्दो नृपात्मजौ सुखासीनौ मुनिश्रेष्ठम् विश्वामित्रमथाब्रवीत् अपि ते मुनिशार्दूल मम माता यशस्विनी दर्शिता राजपुत्राय तपो दीर्घमुपागता अपि रामे महातेजा मम माता यशस्विनी वन्यैरुपाहरत्पूजाम् पूजार्हे सर्वदेहिनाम् अपि रामाय कथितम् यद्वृत्तम् तत्पुरातनम् मम मातुर्महातेजो देवेन दुरनुष्ठितम् अपि कौशिकभद्रम् ते गुरुणा मम सङ्गता मम माता मुनिश्रेष्ठ रामसन्दर्शनादितः अपि मे गुरुणा रामः पूजितः कुशिकात्मजा इहागतो महातेजाः पूजाम् प्राप्य महात्मनः अपि शान्तेन मनसा गुरुर्मे कुशिकात्मजा इहागतेन रामेण पूजितेनाभिवादितः तच्छ्रुत्वा वचनम् तस्य विश्वामित्रो महामुनिः प्रत्युवाच शतानन्दम् वाक्यज्ञो वाक्यकोविदम् नातिक्रान्तम् मुनिश्रेष्ठ यत्कर्तव्यम् कृतम् मया सङ्गता मुनिना पत्नी भार्गवेणेव रेणुका तच्छ्रुत्वा वचनम् तस्य विश्वामित्रस्य धीमतः शतानन्दो महातेजा रामम् वचनमब्रवीत् स्वागतम् ते नरश्रेष्ठदिष्ट्या प्राप्तोऽसि राघव विश्वामित्रम् पुरस्कृत्य महर्षिमपराजितम् अचिन्त्यकर्मा तपसा ब्रह्मर्षिरमितप्रभः विश्वामित्रो महातेजा वेद्म्येनम् परमाम् गतिम् नास्ति धन्यतरो राम त्वत्तोऽन्यो भुवि कश्चन गोप्ता कुशिकपुत्रस्ते येन तप्तम् महत्तपः श्रूयताम् चाभिधास्यामि कौशिकस्य महात्मनः यथा बलम् यथा तत्त्वम् तन्मे निगदतः शृणु राजासीदेश धर्मात्मा दीर्घकालमरिन्दमः धर्मज्ञः कृतविद्यश्च प्रजानाम् च हिते रतः प्रजापतिसुतस्त्वासीत् कुशो नाम महीपतिः कुशस्य पुत्रो बलवान् कुशनाभः सुधार्मिकः कुशनाभसुतस्त्वासीत् गाधिरित्येव विश्रुतः गाधेः पुत्रो महातेजा विश्वामित्रो महामुनिः विश्वामित्रो महातेजाः पालयामास मेदिनीम् बहुवर्षसहस्राणि राजा राज्यमकारयत् कदाचित्तु महातेजा योजयित्वा वरूथिनीम् अक्षौहिणी परिवृतः परिचक्राम मेदिनीम् नगराणि च राष्ट्राणि सरितश्च महागिरीन् आश्रमान् क्रमशो राजा विचरन्नाजगामः वसिष्ठस्याश्रमपदम् नानापुष्पलताद्रुमम् नानामृगगणाकीर्णम् सिद्धचारणसेवितम् देवदानवगन्धर्वैः किन्नरैरुपशोभितम् प्रशान्तहरिणाकीर्णम् द्विजसङ्घनिषेवितम् ब्रह्मर्षिगणसङ्कीर्णम् देवर्षिगणसेवितम् तपश्चरणसंसिद्धैरग्निकल्पैर्महात्मभिः सततम् सङ्कुलम् श्रीमद्ब्रह्मकल्पैर्महात्मभिः अभक्षैर्वायुभक्षैश्च शीर्णपर्णाशनैस्तथा फलमूलाशनैर्दान्तैर्जितदोषैर्जितेन्द्रियैः
ऋषिभिर्वालखिल्यैश्च जपहोमपरायणैः अन्यैर्वैखानसैश्चैव समन्तादुपशोभितम् वसिष्ठस्याश्रमपदम् ब्रह्मलोकमिवापरम् ददर्श जयताम् श्रेष्ठो विश्वामित्रो महाबलः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 51 सर्गः। अथ 52 सर्गः। तम् दृष्ट्वा परमप्रीतो विश्वामित्रो महाबलः प्रणतो विनयाद्वीरो वसिष्ठम् जपताम् वरम् स्वागतम् तव चेत्युक्तो वसिष्ठेन महात्मना आसनम् चास्य भगवान् वसिष्ठो व्यादिदेशः उपविष्टाय च तदा विश्वामित्राय धीमते यथा न्यायम् मुनिवरः फलमूलमुपाहरत् प्रतिगृह्यतु ताम् पूजाम् वसिष्ठाद्राजसत्तमः तपोऽग्निहोत्र शिष्येषु कुशलम् पर्यपृच्छत विश्वामित्रो महातेजा वनस्पतिगणे तदा सर्वत्र कुशलम् प्राह वसिष्ठो राजसत्तमम् सुखोपविष्टम् राजानम् विश्वामित्रम् महातपाः पप्रच्छ जपताम् श्रेष्ठो वसिष्ठो ब्रह्मणः सुतः कच्चित्ते कुशलम् राजन् कच्चिद्धर्मेण रञ्जयन् प्रजाः पालयसे राजन् राजवृत्तेन धार्मिका कच्चित्ते सम्भृता भृत्याः कच्चित् तिष्ठन्ति शासने कच्चित्ते विजिताः सर्वे रिपवो रिपुसूदना कच्चिद्बलेषु कोशेषु मित्रेषु च परम् तपा कुशलम् तेन रव्याघ्रपुत्रपौत्रे तथा नघा सर्वत्र कुशलम् राजा वसिष्ठम् प्रत्युदाहरत् विश्वामित्रो महातेजा वसिष्ठम् विनयान्वितम् कृत्वा तौ सुचिरम् कालम् धर्मिष्ठौ ताः कथास्तदा मुदा परमया युक्तौ प्रीयेताम् तौ परस्परम् ततो वसिष्ठो भगवान् कथाम् ते रघुनन्दन विश्वामित्रमिदम् वाक्यमुवाच प्रहसन्निव आतिथ्यम् कर्तुमिच्छामि बलस्यास्य महाबला तव चैवाप्रमेयस्य यथार्हम् सम्प्रतीच्छ मे सत्क्रियाम् हि भवानेताम् प्रतीच्छतु मया कृताम् राजंस्त्वमतिथिः श्रेष्ठः पूजनीयः प्रयत्नतः एवमुक्तो वसिष्ठेन विश्वामित्रो महामतिः कृतमित्यब्रवीद्राजा पूजावाक्येन मे त्वया फलमूलेन भगवन् विद्यते यत्तवाश्रमे पाद्येन च मनीयेन भगवद्दर्शनेन च सर्वथा च महाप्राज्ञपूजार्हेण सुपूजितः नमस्तेऽस्तु गमिष्यामि मैत्रेणेक्षस्व चक्षुषा एवम् ब्रुवन्तम् राजानम् वसिष्ठम् पुनरेव हि यमन्त्रयत धर्मात्मा पुनः पुनरुदारधीः बाढमित्येव गाधेयो वसिष्ठम् प्रत्युवाचः यथा प्रियम् भगवतस्तथास्तु मुनिपुङ्गव एवमुक्तस्तथा तेन वसिष्ठो जपताम् वरः आजुहावदतः प्रीतः कल्माशीम् धूतकल्मषाम् एह्येहि शबले क्षिप्रम् शृणु चापि वचो मम सबलस्यास्य राजर्षेः कर्तुम् व्यवसितोऽस्म्यहम् भोजनेन महार्हेण सत्कारम् संविधत्स्व मे यस्य यस्य यथा कामम् षड्रसेष्वभिपूजितम् तत्सर्वम् कामधुग्दिव्ये अभिवर्षकृते मम रसेनान्नेन पानेन लेह्य चोष्येण संयुतम् अन्नानान्निचयम् सर्वम् सृजस्व शबले त्वरा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 52 सर्गः। अथ 53 सर्गः। एवमुक्ता वसिष्ठेन शबला शत्रुसूदना विदधे कामधुक्कामान् यस्य यस्येप्सितम् यथा इक्षून्मधूंस्तथा लाजान् मैरेयांश्च वरासवान् पानानि च महार्हाणि भक्ष्यांश्चोच्चावचानपि उष्णाढ्यस्य उदनस्यात्र राशयः पर्वतोपमाः मृष्टान्यन्नानि सूपांश्च दधिकुल्यास्तथैव च नानास्वादुरसानाम् च खाण्डवानाम् तथैव च भोजनानि सुपूर्णानि गौडानि च सहस्रशः सर्वमासीत् सुसन्तुष्टम् हृष्टपुष्टजनायुतम् विश्वामित्रबलम् राम वसिष्ठेन सुतर्पितम् विश्वामित्रो हि राजर्षिर्हृष्टपुष्टस्तदाभवत् सान्तः पुरवरो राजा सब्राह्मणपुरोहितः सामात्यो मन्त्रिसहितः सभृत्यः पूजितस्तदा युक्तः परमहर्षेण वसिष्ठमिदमब्रवीत् पूजितोऽहम् त्वया ब्रह्मन् पूजार्हेण सुसत्कृतः
श्रूयतामभिधास्यामि वाक्यम् वाक्यविशारद गवाम् शतसहस्रेण दीयताम् शबला मम रत्नम् हि भगवन्नेतद्रत्नहारी च पार्थिवः तस्मान्मे शबलाम् देहि ममैषा धर्मतो द्विज एवमुक्तस्तु भगवान् वसिष्ठो मुनिपुङ्गवः विश्वामित्रेण धर्मात्मा प्रत्युवाच महीपतिम् नाहम् शतसहस्रेण नापि कोटिशतैर्गवाम् राजन् दास्यामि शबलाम् राशिभिरजतस्य वा न परित्यागमर्हेयम् मत्सकाशादरिन्दमा शाश्वती शबला मह्यम् कीर्तिरात्मवतो यथा अस्याम् हव्यम् च कव्यम् च प्राणयात्रा तथैव च आयत्तमग्निहोत्रम् च बलिर्होमस्तथैव च स्वाहाकारवषट्कारौ विद्याश्च विविधास्तथा आयत्तमत्र राजर्षे सर्वमेतन्न संशयः सर्वस्वमेतत्सत्येन मम तुष्टिकरी तथा कारणैर्बहुभिराजन्न दास्ये शबलाम् तव वसिष्ठेनैव मुक्तस्तु विश्वामित्रो ब्रवीत्तदा संरब्धतरमत्यर्थम् वाक्यम् वाक्यविशारदः हैरण्यकक्षग्रैवेयान् सुवर्णाङ्कुशभूषितान् ददामि कुञ्जराणाम् ते सहस्राणि 14 हैरण्यानाम् रथानाम् च श्वेताश्वानाम् चतुर्युजाम् ददामि ते शतान्यष्टौ किङ्किणीकविभूषितान् हयानाम् देशजातानाम् कुलजानाम् महौजसाम् 100 10 च ददामि तव सुव्रता नानावर्णविभक्तानाम् वयस्थानाम् तथैव च ददाम्येकाम् गवाम् कोटिम् शबला दीयताम् मम यावदिच्छसि रत्नानि हिरण्यम् वा द्विजोत्तमा तावद्ददामि ते सर्वम् दीयताम् शबला मम एवमुक्तस्तु भगवान् विश्वामित्रेण धीमता न दास्यामीति शबलाम् प्राह राजन् कथञ्चन एतदेव हि मे रत्नमेतदेव हि मे धनम् एतदेव हि सर्वस्वमेतदेव हि जीवितम् दर्शश्च पौर्णमासश्च यज्ञाश्चैवाप्तदक्षिणाः एतदेव हि मे राजन् विविधाश्च क्रियास्तथा अतो मूलाः क्रियाः सर्वा मम राजन्न संशयः बहुना किम् प्रलापेन न दास्ये कामदोहिनीम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 53 सर्गः। अथ 54 सर्गः। कामधेनुम् वसिष्ठोऽपि यदा न त्यजते मुनिः तदास्य शबलाम् राम विश्वामित्रोऽन्वकर्षत नीयमाना तु शबला रामराज्ञा महात्मना दुःखिता चिन्तयामास रुदन्ती शोककर्षिता परित्यक्ता वसिष्ठेन किमहम् सुमहात्मना याहम् राजभृतैर्दीना ह्रियेय भृशदुःखिता किम् मयापकृतम् तस्य महर्षेर्भावितात्मनः यन्मामनागसम् दृष्ट्वा भक्ताम् त्यजति धार्मिकः इति सञ्चिन्तयित्वा तु निःश्वस्य च पुनः पुनः जगामवेगेन तदा वसिष्ठम् परमौजसम् निर्धूयतांस्तदा भृत्याम् 100 शत्रुसूदना जगामानिलवेगेन पादमूलम् महात्मनः शबला सा रुदन्ती च क्रोशन्ती चेदमब्रवीत् वसिष्ठस्याग्रतस्थित्वा रुदन्ती मेघनिस्वना भगवन् किम् परित्यक्ता त्वयाहम् ब्रह्मणः सुता यस्माद्राजभटा माम् हि नयन्ते त्वत्सकाशतः एवमुक्तस्तु ब्रह्मर्षिरिदम् वचनमब्रवीत् शोकसन्तप्तहृदयाम् स्वसारमिव दुःखिता न त्वाम् त्यजामि शबलेनापि मेम कृतम् त्वया एष त्वाम् नयते राजा बलान्मत्तो महाबलः महितुल्यम् बलम् मह्यम् राजा त्वद्य विशेषतः बली राजा क्षत्रियश्च पृथिव्याः पतिरेव च इयमक्षौहिणी पूर्णा गजवाजिरथाकुला हस्तिध्वजसमाकीर्णा तेनासौ बलवत्तरः एवमुक्ता वसिष्ठेन प्रत्युवाच विनीतवत् वचनम् वचनज्ञासा ब्रह्मर्षिमतुलप्रभम् न बलम् क्षत्रियस्याहुर्ब्राह्मणा बलवत्तराः ब्रह्मन् ब्रह्मबलम् दिव्यम् क्षात्राच्च बलवत्तरम् अप्रमेयम् बलम् तुभ्यम् न त्वया बलवत्तरः विश्वामित्रो महावीर्यस्तेजस्तव दुरासदम् नियुङ्क्ष्व माम् महातेजस्तम् ब्रह्मबलसम्भृता तस्य दर्पम् बलम् यत्नम् नाशयामि दुरात्मनः इत्युक्तस्तु तया राम वसिष्ठस्तु महायशाः सृजस्वेति तदोवाच बलम् परबलार्दनम् तस्य तद्वचनम् श्रुत्वा सुरभिः सा सृजत्तदा तस्याहुम्भारवोत्सृष्टाः पल्लवाः 100 नृप
नाशयन्ति बलम् सर्वम् विश्वामित्रस्य पश्यतः स राजा परमक्रुद्धः क्रोधविस्फारिते क्षणः पल्लवान्नाशयामास शस्त्रैरुच्चावचैरपि विश्वामित्रार्दितान् दृष्ट्वा पल्लवान् शतशस्तदा भूय एवासृजद्घोरान् छकान् यवनमिश्रितान् तैरासीत् संवृता भूमिः शकैर्यवनमिश्रितैः प्रभावद्भिर्महावीर्यैर्हेम किञ्जल्कसन्निभैः तीक्ष्णासि पट्टिशधरैर्हेमवर्णाम्बरावृतैः निर्दग्धम् तद्बलम् सर्वम् प्रदीप्तैरिव पावकैः ततोऽस्त्राणि महातेजा विश्वामित्रो मुमोचः तैस्ते यवनकाम्बोजा बर्बराश्चाकुलीकृताः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 54 सर्गः। अथ 55 सर्गः। ततस्तानाकुलान् दृष्ट्वा विश्वामित्रास्त्रमोहितान् वसिष्ठश्चोदयामास कामधुक्सृजयो गतः तस्याहुङ्कारतो जाताः काम्बोजारविसन्निभाः ऊधसश्चाच सम्भूता बर्बराः शस्त्रपाणयः योनिदेशाच्च यवनाः शकृद्देशाच्छकाः स्मृताः रोमकूपेषु म्लेच्छाश्च हारीताः सकिरातकाः तैस्तन्निषोदितम् सर्वम् विश्वामित्रस्य तत्क्षणात् सपदातिगजम् साश्वम् सरथम् रघुनन्दना दृष्ट्वा निषूदितम् सैन्यम् वसिष्ठेन महात्मना विश्वामित्रसुतानाम् तु 100 नानाविधायुधम् अभ्यधावत्सु सङ्क्रुद्धम् वसिष्ठम् जपताम् वरम् हुङ्कारेणैव तान् सर्वान् निर्ददाह महान् ऋषिः ते साश्वरथपादाता वसिष्ठेन महात्मना भस्मीकृता मुहूर्तेन विश्वामित्रसुतास्तथा दृष्ट्वा विनाशितान् सर्वान् बलम् च सुमहायशाः सव्रीडम् चिन्तयाविष्टो विश्वामित्रो भवत्तदा समुद्र इव निर्वेगो भग्नदंष्ट्र इवोरगः उपरक्त इवादित्यः सद्यो निष्प्रभताङ्गतः हतपुत्रबलो दीनो लूनपक्ष इव द्विजः हत सर्वबलोत्साहो निर्वेदम् समपद्यत सपुत्रमेकम् राज्याय पालयेति नियुज्य च पृथिवीम् क्षत्रधर्मेण वनमेवाभ्यपद्यत स गत्वा हिमवत्पार्श्वे किन्नरोरगसेवितम् महादेवप्रसादार्थम् तपस्तेपे महातपाः केनचित्वथ कालेन देवेशो वृषभध्वजः दर्शयामास वरदो विश्वामित्रम् महामुनिम् किमर्थम् तप्यसे राजन् ब्रूहि यत्ते विवक्षितम् वरदोऽस्मि वरो यस्ते काङ्क्षितः सोऽभिधीयताम् एवमुक्तस्तु देवेन विश्वामित्रो महातपाः प्रणिपत्य महादेवम् विश्वामित्रो ब्रवीदिदम् यदि तुष्टो महादेव धनुर्वेदो ममानघ साङ्गोपाङ्गोपनिषदः सरहस्यः प्रदीयताम् यानि देवेषु चास्त्राणि दानवेषु महर्षिषु गन्धर्वयक्षरक्षस्व प्रतिभान्तु ममानघ तव प्रसादाद्भवतु देवदेव ममेप्सितम् एवमस्त्विति देवेशो वाक्यमुक्त्वा गतस्तदा प्राप्य चास्त्राणि देवेशाद्विश्वामित्रो महाबलः दर्पेण महता युक्तो दर्पपूर्णो भवत्तदा विवर्धमानो वीर्येण समुद्र इव पर्वणि हतम् मेने तदा राम वसिष्ठमृषिसत्तमम् ततो गत्वाश्रमपदम् मुमोचास्त्राणि पार्थिवः यैस्तत्तपोवनम् नाम निर्दग्धम् चास्त्रतेजसा उदीर्यमाणमस्त्रम् तद्विश्वामित्रस्य धीमतः दृष्ट्वा विप्रद्रुता भीता मुनयः शतशो दिशः वसिष्ठस्य च ये शिष्या ये च वै मृगपक्षिणः विद्रवन्ति भयाद्भीता नानादिभ्यः सहस्रशः वसिष्ठस्याश्रमपदम् शून्यमासीन्महात्मनः मुहूर्तमिव निःशब्दमासीदीरेण सन्निभम् वदतो वै वसिष्ठस्य माभैरिति मुहुर्मुहुः नाशयाम्यद्य गाधेयम् नीहारमिव भास्करः एवमुक्त्वा महातेजा वसिष्ठो जपताम् वरः विश्वामित्रम् तदा वाक्यम् सरोषमिदमब्रवीत् आश्रमम् चिरसंवृद्धम् यद्विनाशितवानसि दुराचारो हि यन्मूढस्तस्मात् त्वम् न भविष्यसि इत्युक्त्वा परमक्रुद्धो दण्डमुद्यम्य सत्वरः विधूम इव कालाग्निर्यमदण्डमिवापरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 55 सर्गः। अथ 56 सर्गः। एवमुक्तो वसिष्ठेन विश्वामित्रो महाबलः
आग्नेयमस्त्रमुद्दिश्य तिष्ठ तिष्ठेति चाब्रवीत् ब्रह्मदण्डम् समुद्यम्य कालदण्डमिवापरम् वसिष्ठो भगवान् क्रोधादिदम् वचनमब्रवीत् क्षत्रबन्धो स्थितोऽस्म्येष यद्बलम् तद्विदर्शय नाशयाम्यद्यते दर्पम् शस्त्रस्य तव गाधि च क्व च ते क्षत्रियबलम् क्व च ब्रह्मबलम् महत् पश्य ब्रह्मबलम् दिव्यम् मम क्षत्रियपांसना तस्यास्त्रम् गाधिपुत्रस्य घोरमाग्नेयमुत्तमम् ब्रह्मदण्डेन तच्छान्तमग्नेर्वेग इवाम्भसा वारुणम् चैव रौद्रम् च ऐन्द्रम् पाशुपतम् तथा ऐशीकम् चापि चिक्षेप कुपितो गाधिनन्दनः मानवम् मोहनम् चैव गान्धर्वम् स्वापनम् तथा जृम्भणम् मादनम् चैव सन्तापनविलापने शोषणम् दारणम् चैव वज्रमस्त्रम् सुदुर्जयम् ब्रह्मपाशम् कालपाशम् वारुणम् पाशमेव च पिनाकमस्त्रम् दयितम् शुष्कार्द्रे अशनी तथा दण्डास्त्रमथ पैशाचम् क्रौञ्चमस्त्रम् तथैव च धर्मचक्रम् कालचक्रम् विष्णुचक्रम् तथैव च वायव्यम् मथनम् चैव अस्त्रम् हयशिरस्तथा शक्तिद्वयम् च चिक्षेप कङ्कालम् मुसलम् तथा वैद्याधरम् महास्त्रम् च कालास्त्रमथ दारुणम् त्रिशूलमस्त्रम् घोरम् च कापालमथ कङ्कणम् एतान्यस्त्राणि चिक्षेप सर्वाणि रघुनन्दन वसिष्ठे जपताम् श्रेष्ठे तदद्भुतमिवाभवत् तानि सर्वाणि दण्डेन ग्रसते ब्रह्मणः सुतः तेषु शान्तेषु ब्रह्मास्त्रम् क्षिप्तवान् गाधिनन्दनः तदस्त्रमुद्यतम् दृष्ट्वा देवाः साग्निपुरोगमाः देवर्षयश्च सम्भ्रान्ता गन्धर्वाः समहोरगाः त्रैलोक्यमासीत् सन्त्रस्तम् ब्रह्मास्त्रे समुदीरिते तदप्यस्त्रम् महाघोरम् ब्राह्मम् ब्राह्मेण तेजसा वसिष्ठो ग्रसते सर्वम् ब्रह्मदण्डेन राघव ब्रह्मास्त्रम् ग्रसमानस्य वसिष्ठस्य महात्मनः त्रैलोक्यमोहनम् रौद्रम् रूपमासीत् सुदारुणम् रोमकूपेषु सर्वेषु वसिष्ठस्य महात्मनः मरीच्य इव निष्पेतुरग्नेर्धूमाकुलार्चिषः प्राज्वलद्ब्रह्मदण्डश्च वसिष्ठस्य करोद्यतः विधूम इव कालाग्नेर्यमदण्ड इवापरः ततोऽस्तु मन्मुनिगणा वसिष्ठम् जपताम् वरम् अमोघन्ते बलम् ब्रह्मन् स्तेजो धारय तेजसा निगृहीतस्त्वया ब्रह्मन् विश्वामित्रो महाबलः अमोघन्ते बलम् श्रेष्ठलोकाः सन्तु गतव्यथाः एवमुक्तो महातेजाः शमम् चक्रे महाबलः विश्वामित्रो विनिकृतो विनिश्वस्येदमब्रवीत् दिग्बलम् क्षत्रियबलम् ब्रह्म तेजो बलम् बलम् एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे तदेतत्प्रसमीक्ष्याहम् प्रसन्नेन्द्रियमानसः तपो महत्समास्थास्ये यद्वै ब्रह्मत्वकारणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 56 सर्गः। अथ 57 सर्गः। ततः सन्तप्तहृदयः स्मरन्निग्रहमात्मनः विनिश्वस्य कृतवैरो महात्मना सदक्षिणाम् दिशम् गत्वा महिष्या सह राघव तताप परमम् घोरम् विश्वामित्रो महातपाः फलमूलाशनोदान्तश्चचार परमम् तपः अथास्य जज्ञिरे पुत्राः सत्कधर्मपरायणाः हविष्पन्दो मधुष्पन्दो दृढनेत्रो महारथः पूर्णे वर्षसहस्रे तु ब्रह्मा लोकपितामहः अब्रवीन्मधुरम् वाक्यम् विश्वामित्रम् तपोधनम् जिता राजर्षिलोकास्ते तपसा कुशिकात्मजा अनेन तपसा त्वाम् हि राजर्षिरिति विद्महे एवमुक्त्वा महातेजा जगाम सह दैवतैः त्रिविष्टपम् ब्रह्मलोकम् लोकानाम् परमेश्वरः विश्वामित्रोऽपि तच्छ्रुत्वा ह्रिया किञ्चिदवाङ्मुखः दुःखेन महताविष्टः समन्युरिदमब्रवीत् तपश्च सुमहत्तप्तम् राजर्षिरिति माम् विदुः देवाः सर्षिगणाः सर्वे नास्ति मन्ये तपः फलम् एवम् निश्चित्य मनसा भूय एव महातपाः तपश्चचार धर्मात्मा काकुत्स्थपरमात्मवान् एतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः त्रिशङ्कुरिति विख्यात इक्ष्वाकुकुलवर्धनः तस्य बुद्धिः समुत्पन्ना यजेयमिति राघव गच्छेयम् स्वशरीरेण देवतानाम् पराम् गतिम् वसिष्ठम् स समाहूय कथयामास चिन्तितम् अशक्यमिति चाप्युक्तो वसिष्ठेन महात्मना
प्रत्याख्यातो वसिष्ठेन स ययौ दक्षिणाम् दिशम् ततस्तत्कर्म सिद्ध्यर्थम् पुत्रांस्तस्य गतो नृपः वासिष्ठादीर्घतपसस्तपो यत्र हि ते पिरे त्रिशङ्कस्तु महातेजाः 100 परमभास्वरम् वसिष्ठपुत्रान् ददृशे तप्यमानान् मनस्विनः सोऽभिगम्य महात्मानः सर्वानेव गुरोः सुतान् अभिवाद्यानुपूर्वेण ह्रिया किञ्चिदवाङ्मुखः अब्रवीत्स महात्मानः सर्वानेव कृताञ्जलिः शरणम् वः प्रपन्नोऽहम् शरण्यान् शरणम् गतः प्रत्याख्यातो हि भद्रम् वो वसिष्ठेन महात्मना यष्टुकामो महायज्ञम् तदनुज्ञातुमर्हथा गुरुपुत्रानहम् सर्वान् नमस्कृत्य प्रसादये शिरसा प्रणतो याचे ब्राह्मणांस्तपसि स्थितान् ते माम् भवन्तः सिद्ध्यर्थम् याजयन्तु समाहिताः सशरीरो यथाहम् वै देवलोकमवाप्नुयाम् प्रत्याख्यातो वसिष्ठेन गतिमन्यान् तपोधनाः गुरुपुत्रानृते सर्वान्नाहम् पश्यामि काञ्चन इक्ष्वाकूणाम् हि सर्वेषाम् पुरोधाः परमागतिः तस्मादनन्तरम् सर्वे भवन्तो दैवतम् मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 57 सर्गः। अथाष्टपञ्चाशः सर्गः। ततस्त्रिशङ्कोर्वचनम् श्रुत्वा क्रोधसमन्वितम् ऋषिपुत्रशतम् राम राजानमिदमब्रवीत् प्रत्याख्यातोऽसि दुर्मेधो गुरुणा सत्यवादिना तम् कथम् समतिक्रम्य शाखान्तरमुपेयिवान् इक्ष्वाकूणाम् हि सर्वेषाम् पुरोधाः परमागतिः न चातिक्रमितुम् शक्यम् वचनम् सत्यवादिनः अशक्यमिति सोवाच वसिष्ठो भगवान् ऋषिः तम् वयम् वै समाहर्तुम् कर्तुम् शक्ताः कथञ्चन बालिशस्त्वम् नरश्रेष्ठ गम्यताम् स्वपुरम् पुनः याजने भगवान् शक्तस्त्रैलोक्यस्यापि पार्थिव अवमानम् कथम् कर्तुम् तस्य शक्ष्यामहे वयम् तेषाम् तद्वचनम् श्रुत्वा क्रोधपर्याकुलाक्षरम् स राजा पुनरेवैतानिदम् वचनमब्रवीत् प्रत्याख्यातो भगवता गुरुपुत्रैस्तथैव हि अन्याम् गतिम् गमिष्यामि स्वस्ति वोऽस्तु तपोधनाः ऋषिपुत्रास्तु तच्छ्रुत्वा वाक्यम् घोराभिसंहितम् शेपुः परमसङ्क्रुद्धाश्चण्डालत्वम् गमिष्यसि इत्युक्त्वा ते महात्मानो विविशुस्वम् स्वमाश्रमम् अथ रात्र्याम् व्यतीतायाम् राजा चण्डालताम् गतः नीलवस्त्रधरो नीलः पुरुषोध्वस्तमूर्धजः चित्यमाल्याङ्गरागश्च आयसाभरणोऽभवत् तम् दृष्ट्वा मन्त्रिणः सर्वे त्यज्य चण्डालरूपिणम् प्राद्रवन्सहिता रामपौरायेऽस्यानुगामिनः एको हि राजा काकुत्स्थ जगाम परमात्मवान् दह्यमानो दिवारात्रम् विश्वामित्रम् तपोधनम् चण्डालरूपिणम् राममुनिः कारुण्यमागतः कारुण्यात् स महातेजा वाक्यम् परमधार्मिकः इदम् जगादभद्रम् ते राजानम् घोरदर्शनम् किमागमनकार्यम् ते राजपुत्रमहाबल अयोध्याधिपते वीरशापाच्चण्डालताम् गतः अथ तद्वाक्यमाकर्ण्य राजा चण्डालताम् गतः अब्रवीत् प्राञ्जलिर्वाक्यम् वाक्यज्ञो वाक्यकोविदम् प्रत्याख्यातोऽस्मि गुरुणा गुरुपुत्रैस्तथैव च अनवाप्यैव तम् कामम् मया प्राप्तो विपर्ययः सशरीरो दिवम् यायामिति मे सौम्यदर्शन मया चेष्टम् क्रतुशतम् तच्च नावाप्यते फलम् अनृतम् नोक्तपूर्वम् मे न च वक्ष्ये कदाचन कृच्छ्रेष्वपि गतः सौम्य क्षत्रधर्मेण ते शपे यज्ञैर्बहुविधैरिष्टम् प्रजाधर्मेण पालिताः गुरवश्च महात्मानः शीलवृत्तेन तोषिताः धर्मे प्रयतमानस्य यज्ञम् चाहर्तुमिच्छतः परितोषम् न गच्छन्ति गुरवो मुनिपुङ्गवा दैवमेव परम् मन्ये पौरुषम् तु निरर्थकम् दैवेनाक्रम्यते सर्वम् दैवम् हि परमागतिः तस्य मे परमार्थस्य प्रसादमभिकाङ्क्षतः कर्तुमर्हसि भद्रन्ते दैवोपहत कर्मणः नान्याम् गतिम् गमिष्यामि नान्यच्छरणमस्ति मे दैवम् पुरुषकारेण निवर्तयितुमर्हसि इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 58 सर्गः। अथैकोनषष्टितमः सर्गः।
तवाक्यम् तु राजानम् कृपया कृषिकात्मजः अब्रवीन्मधुरम् वाक्यम् साक्षात् चण्डालताम् गतम् इक्ष्वाको स्वागतम् वत्स जानामि त्वाम् सुधार्मिकम् शरणम् ते प्रदास्यामि मा भैषीर्नृपपुङ्गव अहमामन्त्रये सर्वान् महर्षीन् पुण्यकर्मणः यज्ञसाह्यकरान् राजंस्ततो यक्ष्यसि निर्वृतः गुरुशापकृतम् रूपम् यदिदम् त्वयि वर्तते अनेन सह रूपेण सशरीरो गमिष्यसि हस्तप्राप्तमहम् मन्ये स्वर्गम् तव नराधिप यस्त्वम् कौशिकमागम्य शरण्यम् शरणागतः एवमुक्त्वा महातेजाः पुत्रान् परमधार्मिकान् व्यादिदेशमहाप्राज्ञान् यज्ञसंभारकारणात् सर्वान् शिष्यान् समाहूय वाक्यमेतदुवाचः सर्वान् ऋषीन् समासिष्ठानानयध्वम् ममाज्ञया स शिष्यान् सुहृदश्चैव सर्त्विजः सुबहुश्रुतान् यदन्यो वचनम् ब्रूयान् मद्वाक्यबलचोदितः तत्सर्वमखिलेनोक्तम् ममाख्येयमनादृतम् तस्य तद्वचनम् श्रुत्वा दिशो जग्मुस्तदाज्ञया आजग्मुरथ देशेभ्यः सर्वेभ्यो ब्रह्मवादिनः ते च शिष्याः समागम्य मुनिम् ज्वलित तेजसम् ऊचुश्च वचनम् सर्वम् सर्वेषाम् ब्रह्मवादिनाम् श्रुत्वा ते वचनम् सर्वे समायान्ति द्विजातयः सर्वदेशेषु चागच्छन् वर्जयित्वा महोदयम् वासिष्ठम् यच्छतम् सर्वम् क्रोधपर्याकुलाक्षरम् यथाह वचनम् सर्वम् शृणुत्वम् मुनिपुङ्गव क्षत्रियो याजको यस्य चण्डालस्य विशेषतः कथम् सदसि भोक्तारो हविस्तस्य सुरर्षयः ब्राह्मणा वा महात्मानो भुक्त्वा चाण्डालभोजनम् कथम् स्वर्गम् गमिष्यन्ति विश्वामित्रेण पालिताः एतद्वचननैष्ठुर्यमूचुः संरक्तलोचनाः वासिष्ठा मुनिशार्दूल सर्वे सह महोदयाः तेषाम् तद्वचनम् श्रुत्वा सर्वेषाम् मुनिपुङ्गवः क्रोधसंरक्तनयनः सरोषमिदमब्रवीत् यद्दूषयन्त्यदुष्टम् माम् तप उग्रम् समास्थितम् भस्मीभूता दुरात्मानो भविष्यन्ति न संशयः अद्य ते कालपाशेन नीता वैवस्वतक्षयम् सप्तजातिशतान्येव मृतपाः सम्भवन्तु ते श्वमांसनियताहारा मुष्टिका नाम निर्घृणाः विकृताश्च विरूपाश्च लोकाननुचरन्त्विमान् महोदयश्च दुर्बुद्धिर्मामदूष्यम् ह्यदूषयत् दूषितः सर्वलोकेषु निषादत्वम् गमिष्यति प्राणातिपातनिरतो निरनुक्रोशताम् गतः दीर्घकालम् मम क्रोधात् दुर्गतिम् वर्तयिष्यति एतावदुक्त्वा वचनम् विश्वामित्रो महातपाः विरराम महातेजा ऋषिमध्ये महामुनिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 59तमः सर्गः। अथ 60तमः सर्गः। तपोबलहतान् ज्ञात्वा वासिष्ठान् समहोदयान् ऋषिमध्ये महातेजा विश्वामित्रोऽभ्यभाषत अयमिक्ष्वाकुदायादस्त्रिशङ्कुरिति विश्रुतः धर्मिष्ठश्च वदान्यश्च माम् चैव शरणम् गतः स्वेनानेन शरीरेण देवलोकजिगीषया यथायम् स्वशरीरेण देवलोकम् गमिष्यति तथा प्रवर्त्यताम् यज्ञो भवद्भ्यश्च मया सह विश्वामित्रवचः श्रुत्वा सर्व एव महर्षयः ऊचुः समेताः सहसा धर्मज्ञा धर्मसंहितम् अयम् कुशिकदायादो मुनिः परमकोपनः यदाह वचनम् सम्यगेतत्कार्यम् न संशयः अग्निकल्पो हि भगवान् शापम् दास्यति रोषतः तस्मात् प्रवर्त्यताम् यज्ञः सशरीरो यथा दिवि गच्छेदिक्ष्वाकुदायादो विश्वामित्रस्य तेजसा ततः प्रवर्त्यताम् यज्ञः सर्वे समधितिष्ठत एवमुक्त्वा महर्षयः सञ्जहृस्ताः क्रियास्तदा याजकश्च महातेजा विश्वामित्रो भवत्क्रतौ ऋत्विजश्चानुपूर्येण मन्त्रवन्मन्त्रकोविदाः चक्रुः सर्वाणि कर्माणि यथा कल्पम् यथा विधि ततः कालेन महता विश्वामित्रो महातपाः चकारावाहनम् तत्र भागार्थम् सर्वदेवताः नाभ्यागमंस्तदा तत्र भागार्थम् सर्वदेवताः ततः कोपसमाविष्टो विश्वामित्रो महामुनिः श्रुवमुद्यम्य सक्रोधस्त्रिशङ्कुमिदमब्रवीत् पश्य मे तपसो वीर्यम् स्वार्जितस्य नरेश्वर एष त्वाम् स्वशरीरेण नयामि स्वर्गमोजसा दुष्प्रापम् स्वशरीरेण स्वर्गम् गच्छ नरेश्वर स्वार्जितम् किञ्चिदप्यस्ति मया हि तपसः फलम् राजंस्त्वम् तेजसा तस्य सशरीरो दिवम् व्रज
उक्तवाक्ये मुनौ तस्मिन् सशरीरो नरेश्वरः दिवम् जगाम काकुत्स्थमुनीनाम् पश्यताम् तदा स्वर्गलोकम् गतम् दृष्ट्वा त्रिशङ्कुम् पाकशासनः सह सर्वैः सुरगणैरिदम् वचनमब्रवीत् त्रिशङ्को गच्छ भूयस्त्वम् नासि स्वर्गकृतालयः गुरुशापहतो मूढपत भूमिमवाक्षिराः एवमुक्तो महेन्द्रेण त्रिशङ्कुरपतत् पुनः विक्रोशमानस्त्राहीति विश्वामित्रम् तपोधनम् तच्छ्रुत्वा वचनम् तस्य क्रोशमानस्य कौशिकः रोषमाहारयत्तीव्रम् तिष्ठ तिष्ठेति चाब्रवीत् ऋषिमध्ये स तेजस्वी प्रजापतिरिवापरः सृजन् दक्षिणमार्गस्थान् सप्तर्षीनपरान् पुनः नक्षत्रवंशमपरमसृजत् क्रोधमूर्च्छितः दक्षिणाम् दिशमास्थाय ऋषिमध्ये महायशाः सृष्ट्वा नक्षत्रवंशम् च क्रोधेन कलुषीकृतः अन्यमिन्द्रम् करिष्यामि लोको वा स्यादनिन्द्रकः दैवतान्यपि सक्रोधात् सृष्टुम् समुपचक्रमे ततः परमसम्भ्रान्ताः सर्षिसङ्घाः सुरासुराः विश्वामित्रम् महात्मानमूचुः स्वानुनयम् वचः अयम् राजा महाभागगुरुशापपरीक्षतः सशरीरो दिवम् यातु नार्हत्येव तपोधना तेषाम् तद्वचनम् श्रुत्वा देवानाम् मुनिपुङ्गवः अब्रवीत्सु महद्वाक्यम् कौशिकः सर्वदेवताः सशरीरस्य भद्रम् वस्त्रिशङ्कोरस्य भूपतेः आरोहणम् प्रतिज्ञातम् नानृतम् कर्तुमुत्सहे स्वर्गोऽस्तु सशरीरस्य त्रिशङ्कोरस्य शाश्वतः नक्षत्राणि च सर्वाणि मामकानि ध्रुवाण्यथा यावल्लोका धरिष्यन्ति तिष्ठन्त्वेतानि सर्वशः यत्कृतानि सुराः सर्वे तदनुज्ञातुमर्हथ एवमुक्ताः सुराः सर्वे प्रत्योचुर्मुनिपुङ्गवम् एवम् भवतु भद्रन्ते तिष्ठन्त्वेतानि सर्वशः गगनेतान्यनेकानि वैश्वानरपथाद्बहिः नक्षत्राणि मुनिश्रेष्ठ तेषु ज्योतिषु जाज्वलन् अवाक्षिरास्त्रिशङ्कुश्च तिष्ठत्वमरसन्निभः अनुयास्यन्ति चैतानि ज्योतींषि नृपसत्तमम् कृतार्थम् कीर्तिमन्तम् च स्वर्गलोकगतम् यथा विश्वामित्रस्तु धर्मात्मा सर्वदेवैरभिष्टुतः ऋषिमध्ये महातेजा बाढमित्येव देवताः ततो देवा महात्मानो ऋषयश्च तपोधनाः जग्मुर्यथागतम् सर्वे यज्ञस्यान्ते नरोत्तमा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 6तमः सर्गः। स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्याय्येन मार्गेण महीम् महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयम् क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदाम् शतम् चरितम् रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् प्रोक्तम् महापातकनाशनम् शृण्वन् रामायणम् भक्त्या यः पादम् पदमेव वा स याति ब्रह्मणस्थानम् ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः यन्मङ्गलम् सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम् यन्मङ्गलम् सुपर्णस्य विनता कल्पयत्पुरा अमृतम् प्रार्थयानस्य तत्ते भवतु मङ्गलम् मङ्गलम् कोसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् अमृतोत्पादने दैत्यान् घतो वज्रधरस्य यत् अदितिर्मङ्गलम् प्रादात् तत्ते भवतु मङ्गलम् त्रीन् विक्रमान् प्रक्रमतो विष्णोरमित तेजसः यदासीन्मङ्गलम् राम तत्ते भवतु मङ्गलम् ऋषयः सागराद्वीपा वेदा लोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायेति समर्पयामि।